भक्तों से एक एक मिनट मेरा सेंटेंस खत्म होने दो। अनम्यूट हो जाइए, अनम्यूट हो जाइए प्रभु जी। हरे कृष्णा। नरसिंह ऋण विमोचन स्तोत्रम अब हम रिकॉर्ड करेंगे पूरा। अतः श्री नरसिंह ऋण विमोचन स्तोत्रः ध्यानम् वागीशायस्य वदने लक्ष्मीर्यस्य च वक्षसि यस्यास्ते हृदये संवित्तम् नरसिंहम् भजे। देवता कार्य सिद्ध्यर्थम सभास्तंभ समुद्भवम् श्री नरसिंहं महावीरम् नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गम् भक्तानां वरदायकम् श्री नरसिंहं महावीरम् नमामि ऋणमुक्तये। आन्त्रमालाधरम् शङ्खचक्राब्जायुधधारिणम् श्री नरसिंहं महावीरम् नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नम् कद्रुजविषनाशनम् श्री नरसिंहं महावीरम् नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ते भयनाशनम् श्री नरसिंहं महावीरम् नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशम् दैत्येश्वरविदारिणम् श्री नरसिंहं महावीरम् नमामि ऋणमुक्तये।
क्रूरग्रहै पीडितानां भक्तानाम् अभयप्रदम् श्रीनरसिंहं महावीरम् नमामि ऋणमुक्तये। वेद वेदांत यज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनरसिंहं महावीरम् नमामि ऋणमुक्तये। विद्या विजयदायकम् पुत्रपौत्रादिवर्धनम् श्रीनरसिंहं महावीरम् नमामि ऋणमुक्तये। भुक्तिमुक्ति प्रदायकम् सर्वसिद्धिकर नृणाम् श्रीनरसिंहं महावीरम् नमामि ऋणमुक्तये। य इदं पठते नित्यम् ऋणमोचन संजितम् अनृणे जायते सत्यो धनं शीघ्रम् अवाप्नुयात्। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। इति श्री नरसिंह विमोचन स्तोत्रम संपूर्णम। हरे